चैतन्यं सुमनं मनं मनमनं मानं मनं मानसं विश्वासारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं वैकुण्ठाधिपते भवं भवभवं भावं भवं सम्भवम् ॐ चैतन्यं सुमनं मनं मनमनं मानं मनं मानसं विश्वासारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं वैकुण्ठाधिपते भवं भवभवं भावं भवं सम्भवम् ॐ चैतन्यं सुमनं मनं मनमनं मानं मनं मानसं विश्वासारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं वैकुण्ठाधिपते भवं भवभवं भावं भवं सम्भवम् ॐ चैतन्यं सुमनं मनं मनमनं मानं मनं मानसं विश्वासारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं वैकुण्ठाधिपते भवं भवभवं भावं भवं सम्भवम् ॐ चैतन्यं सुमनं मनं मनमनं मानं मनं मानसं विश्वासारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं वैकुण्ठाधिपते भवं भवभवं भावं भवं सम्भवम् ॐ चैतन्यं सुमनं मनं मनमनं मानं मनं मानसं विश्वासारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं वैकुण्ठाधिपते भवं भवभवं भावं भवं सम्भवम् ॐ चैतन्यं सुमनं मनं मनमनं मानं मनं मानसं विश्वासारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं वैकुण्ठाधिपते भवं भवभवं भावं भवं सम्भवम् ॐ चैतन्यं सुमनं मनं मनमनं मानं मनं मानसं विश्वासारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं वैकुण्ठाधिपते भवं भवभवं भावं भवं सम्भवम् ॐ चैतन्यं सुमनं मनं मनमनं मानं मनं मानसं विश्वासारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं वैकुण्ठाधिपते भवं भवभवं भावं भवं सम्भवम् ॐ चैतन्यं सुमनं मनं मनमनं मानं मनं मानसं विश्वासारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं वैकुण्ठाधिपते भवं भवभवं भावं भवं सम्भवम् ॐ चैतन्यं सुमनं मनं मनमनं मानं मनं मानसं विश्वासारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं वैकुण्ठाधिपते भवं भवभवं भावं भवं सम्भवम् ॐ चैतन्यं सुमनं मनं मनमनं मानं मनं मानसं विश्वासारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं वैकुण्ठाधिपते भवं भवभवं भावं भवं सम्भवम् ॐ चैतन्यं सुमनं मनं मनमनं मानं मनं मानसं विश्वासारसरं सरं सरसरं सारं सरं वासरं माया
मायाजालधवं धवं धवधवं धावं धवं माधवं वैकुण्ठाधिपते भवं भवभवं भावं भवं सम्भवम् ॐ चैतन्यं सुमनं मनं मनमनं मानं मनं मानसं विश्वासारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं वैकुण्ठाधिपते भवं भवभवं भावं भवं सम्भवम् ॐ चैतन्यं सुमनं मनं मनमनं मानं मनं मानसं विश्वासारसरं सरं सरसरं सारं सरं वासरं मायाजालधवं धवं धवधवं धावं धवं माधवं वैकुण्ठाधिपते भवं भवभवं भावं भवं सम्भवम्